श्रीगणेशाय नमः। अथ श्री महाकाल शनि मृत्युञ्जय स्तोत्र। ध्यान। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गी त्रिदण्डी शरचापहस्तः शम्भुर्महाकालशनिः पुरारिर्जयत्यशेषासुरनाशकारी। अथ विनियोगः। ॐ अस्य श्री महाकाल शनिमृत्युञ्जय स्तोत्रमन्त्रस्य पिप्पलादिऋषिः, अनुष्टुप् छन्दः, महाकाल शनिर्देवता, शं बीजम्, आयसो शक्तिः, कालपुरुषायेति कीलकम्। मम कालापमृत्युनिवारणार्थे पाठे विनियोगः। अथ दृश्यादिन्यासः। ॐ पिप्पलादऋषये नमः शिरसि। ॐ अनुष्टुप् छन्दसे नमः मुखे। ॐ महाकाल शनिदेवतायै नमः हृदि। ॐ शं बीजाय नमः गुह्ये। ॐ आयसि शक्तये नमः पादयोः। ॐ कालपुरुषं कीलकाय नमः नाभौ। ॐ विनियोगाय नमः सर्वाङ्गे। अथ करन्यासः। ॐ पिप्पलादऋषये नमः अङ्गुष्ठाभ्यां नमः। ॐ अनुष्टुप् छन्दसे नमः तर्जनीभ्यां नमः। ॐ महाकाल शनिदेवतायै नमः मध्यमाभ्यां नमः। ॐ शं बीजाय नमः अनामिकाभ्यां नमः। ॐ आयसी शक्तये नमः कनिष्ठिकाभ्यां नमः। ॐ कालपुरुषं कीलकाय नमः करतलकरपृष्ठाभ्यां नमः। अथ हृदयादिन्यासः। ॐ पिप्पलादऋषये हृदयाय नमः। ॐ अनुष्टुप् छन्दसे शिरसे स्वाहा। ॐ महाकाल शनिदेवतायै शिखायै वषट्। ॐ शं बीजे कवचाय हुम्। ॐ आयसी शक्तये नेत्रत्रयाय वषट्। ॐ कालपुरुषाय अस्त्राय फट्। अथ देहन्यासः। ॐ महोग्रं मूर्ध्नि। ॐ वैवस्वतं मुखे। ॐ मन्दं गले। ॐ महाग्रहं बाहवोः। ॐ महाकालं हृदये। ॐ कृशतनुं गुह्ये। ॐ तुडुचरं जान्वो। ॐ शनैश्चरं पादयोः। ॐ श्रीगणेशाय नमः। ॐ श्रीशनैश्चराय नमः। अथ शनैश्चर मृत्युञ्जय स्तोत्र। ॐ महाकाल शनिमृत्युञ्जयाय नमः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर्जयत्यशेषासुरनाशकारी। मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिर्मृत्युञ्जयस्तोत्रं। ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत्स्तवं शुभम्। प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्रीशङ्कर उवाच। नित्ये प्रिये तमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवधुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणम् आयुवृद्धिकरं नृणां। यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत्। गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत्। हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत्। जान्वों तुडुचरं न्यस्य पादयोस्तु शनैश्चरम्। एवं न्यासविधिं कृत्वा पश्चात्कालात्मनः शनैः। न्यासं ध्यानं प्रवक्ष्यामि तनौ स्यार्वा पठेन्नरः। कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः। कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते। मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः। भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः। सौरये च नमस्तेस्तु गण्डयोर्विन्यसेद् ऋतून्। श्रावणं भावयेद्दक्षिणयोर्नमः कृष्णनिभाय च। महोग्राय नमो भार्दं तथा श्रवणयोर्न्यसेत्। नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे। नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत्। मार्गशीर्षन्यसेद्बाह्वोर्महारौद्राय ते नमः। ऊर्ध्वलोकाय निवासाय पौषं तु हृदये न्यसेत्। नमः कालप्रबोधाय माघं वै चोदरे न्यसेत्। मन्दगाय नमो मेढ्रे न्यसेद्वरफाल्गुनं तथा। ऊर्वोर्न्यसेच्चैत्रमासं नमः शिवो भवाय च। वैशाखं विन्यसेज्जान्वोर्नमः संवर्तकाय च। जङ्घयोर्भावयेज्ज्येष्ठं भैरवाय नमस्तथा। आषाढं पाद्योश्चैव शनये च नमस्तथा। कृष्णपक्षं च क्रूराय नमः आपादमस्तके। न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च। न्यसेन्मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत्। न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च। विष्णुभं भावयेज्जङ्घो भये शिष्टतमाय ते। जानुद्वये धनिष्ठां च न्यसेत्कृष्णरुचे नमः। ऊरुद्वये वारुणान् न्यसेत्कालभृते नमः। पूर्वभाद्रं न्यसेन्मेढ्रे जटाजूटधराय च। पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा। रेवतीं च न्यसेन्नाभो नमो मन्दचराय च। गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च। नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्। न्यसेत्कृत्तिकां हृदये नमस्तैलप्रियाय च। रोहिणीं भावयेद्धस्ते नमस्ते खड्गधारिणे। मृगं न्यसेत्तद्वाम हस्ते त्रिदण्डोल्लसिताय च। दक्षोर्ध्वभावयेद्रौद्रं नमो वै बाणधारिणे। पुनर्वसु मूर्ध नमो वै चापधारिणे। तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहौ चोग्रचापाय ते नमः। मघां विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगरक्षं च नमः क्रूरग्रहाय च। भावयेद्दक्षनासायाम् अर्यमाणश्च योगिने। भावयेद्वामनासायां हस्तरक्षं धारिणे नमः। त्वाष्ट्रं न्यसेद्दक्षकर्णे कृशरान्नप्रियाय ते। स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयाय ते। विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये। मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनाय ते। साक्रं न्यसेच्च शिरसि नमः संवर्तकाय च। विस्कुम्भं भावयेच्छीर्षे सन्धौ कालाय ते नमः। प्रीतियोगं भ्रुवोः सन्धौ महामन्दं नमोऽस्तु ते। नेत्रयोः सन्धावायुष्मद् योगं भीष्माय ते नमः। सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च। शोभनं भावयेत्कर्णे सन्धौ पिण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत्। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च। तन्मूलसन्धौ शूलं च न्यसेद् उग्राय ते नमः। तत्कूर्परे न्यसेद्गण्डे नित्यानन्दाय ते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तदङ्गुलीमूल सन्धौ कृष्णाय ते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः। तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांस दक्षपार्श्व सन्धौ कालात्मने नमः। परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते। न्यसेद्दक्षोरुसन्धौ च शिवं वै कालसाक्षिणे। तज्जानौ भावयेत्सिद्धिं महादेहाय ते नमः। साध्यं न्यसेच्च तद्गुल्फ सन्धौ घोराय ते नमः। न्यसेत्तदङ्गुलीसन्धौ शुभं रौद्राय ते नमः। न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो। न्यसेत् सद्योगिने नमः। ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः। न्यसेत्तदङ्गुलीसन्धौ नमो भव्याय वै धृतिं। चर्मणि भवकर्णं भावयेद्यज्वने नमः। बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते। कौलवं भावयेदस्थि नमस्ते सर्वभक्षिणे। तैतिलं भावयेन्मसि आममांसप्रियाय ते। गरं न्यसेद्वपायां च सर्वग्रासाय ते नमः। न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते। वीर्ये विभावयेद्विष्टिं नमो मन्युग्रतेजसे। रुद्रमित्रपितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्थाय खेचराय स्वरूपिणे। पुरुहूत शतमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावयेन्नमः। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तञ्चराश्चैव वरुणार्यमयोनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये। वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुध्न्यपूषा जपस्दस्त्राश्च भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे। राशिनाशाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रिश्च विभावयेत्। ऊर्ध्वहस्तदक्षनखेष्वत्यकालाय ते नमः। तुलोच्चस्थाय सौम्याय नक्रकुम्भगृहाय च। समीरत्वष्टजीवाश्च विष्णुतिग्मद्युतिन्यसेत्। ऊर्ध्ववामहस्तनखेष्वन्यग्रहनिवारिणे। तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च न्यसेद्भीमदृशे नमः। सोमवारं न्यसेदास्ये नमो मृतप्रियाय च। भौमवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिकान्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानां मघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसारो भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चण्डीशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुकसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसीसोऽभि स्थिरात्मा विद्युतायुतः। नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये। ज्वराः सर्वे विनश्यन्ति दद्रो विस्फोटकच्छुकाः। दिवाशौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्मरक्षे च यदा शौरिर्जपेदेतत्सहस्रकम्। वेधगे वामवेधे वा जपेदर्धसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा तत्तद्राशौ भवेद्यावत् पठेत्तावद्दिनावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रयं वाथ शतयुग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे ह्यथवा जलसन्निधौ। पुण्यक्षेत्रेष्वत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायुर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदिच्छेत् आत्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। श्रीशनिदेवार्पणमस्तु। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर्जयत्यशेषा सुरनाशकारी। मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं। तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत्स्तवं शुभं। प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रिये तमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवधुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणम् आयुवृद्धिकरं नृणां। यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जान्वों तुडुचरं न्यस्य पादयोस्तु शनैश्चरम्। एवं न्यासविधिं कृत्वा पश्चात्कालात्मनः शनैः न्यासं ध्यानं प्रवक्ष्यामि तनौ स्यार्वा पठेन्नरः। कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते। मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत्प्रभवाद्यब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः। सौरये च नमस्तेस्तु गण्डयोर्विन्यसेद् ऋतून्। श्रावणं भावयेद्दक्ष्णोर्नमः कृष्णनिभाय च। महोग्राय नमो भार्दं तथा श्रवणयोर्न्यसेत्। नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे। नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत्। मार्गशीर्षन्यसेद्बाह्वोर्महारौद्राय ते नमः। ऊर्ध्वलोकाय निवासाय पौषं तु हृदये न्यसेत्। नमः कालप्रबोधाय माघं वै चोदरे न्यसेत्। मन्दगाय नमो मेढ्रे न्यसेद्वरफाल्गुनं तथा। ऊर्वोर्न्यसेच्चैत्रमासं नमः शिवो भवाय च। वैशाखं विन्यसेज्जान्वोर्नमः संवर्तकाय च। जङ्घयोर्भावयेज्ज्येष्ठं भैरवाय नमस्तथा। आषाढं पाद्योश्चैव शनये च नमस्तथा। कृष्णपक्षं च क्रूराय नमः आपादमस्तके। न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च। न्यसेन्मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत्। न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च। विष्णुभं भावयेज्जङ्घो भये शिष्टतमाय ते। जानुद्वये धनिष्ठां च न्यसेत्कृष्णरुचे नमः। ऊरुद्वये वारुणान् न्यसेत्कालभृते नमः। पूर्वभाद्रं न्यसेन्मेढ्रे जटाजूटधराय च। पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा। रेवतीं च न्यसेन्नाभो नमो मन्दचराय च। गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च। नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्। न्यसेत्कृत्तिकां हृदये नमस्तैलप्रियाय च। रोहिणीं भावयेद्धस्ते नमस्ते खड्गधारिणे। मृगं न्यसेत्तद्वाम हस्ते त्रिदण्डोल्लसिताय च। दक्षोर्धभावयेद्रौद्रं नमो वै बाणधारिणे। पुनर्वसु मूर्ध नमो वै चापधारिणे। तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहौ चोग्रचापाय ते नमः। मघां विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगरक्षं च नमः क्रूरग्रहाय च। भावयेद्दक्षनासायाम् अर्यमाणश्च योगिने। भावयेद्वामनासायां हस्तरक्षं धारिणे नमः। त्वाष्ट्रं न्यसेद्दक्षकर्णे कृशरान्नप्रियाय ते। स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयाय ते। विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये। मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनाय ते। साक्रं न्यसेच्च शिरसि नमः संवर्तकाय च। विस्कुम्भं भावयेच्छीर्षे सन्धौ कालाय ते नमः। प्रीतियोगं भ्रुवोः सन्धौ महामन्दं नमोऽस्तु ते। नेत्रयोः सन्धावायुष्मद् योगं भीष्माय ते नमः। सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च। शोभनं भावयेत्कर्णे सन्धौ पिण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत्। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च। तन्मूलसन्धौ शूलं च न्यसेद् उग्राय ते नमः। तत्कूर्परे न्यसेद्गण्डे नित्यानन्दाय ते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तदङ्गुलीमूल सन्धौ कृष्णाय ते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः। तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांस दक्षपार्श्व सन्धौ कालात्मने नमः। परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते। न्यसेद्दक्षोरुसन्धौ च शिवं वै कालसाक्षिणे। तज्जानौ भावयेत्सिद्धिं महादेहाय ते नमः। साध्यं न्यसेच्च तद्गुल्फ सन्धौ घोराय ते नमः। न्यसेत्तदङ्गुलीसन्धौ शुभं रौद्राय ते नमः। न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत् सद्योगिने नमः। ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः। न्यसेत्तदङ्गुलीसन्धौ नमो भव्याय वै धृतिं। चर्मणि भवकर्णं भावयेद्यज्वने नमः। बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते। कौलवं भावयेदस्थि नमस्ते सर्वभक्षिणे। तैत्तिलं भावयेन्मसि आममांसप्रियाय ते। गरं न्यसेद्वपायां च सर्वग्रासाय ते नमः। न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते। वीर्ये विभावयेद्विष्टिं नमो मन्युग्रतेजसे। रुद्रमित्रपितृवसु वारिण्येताश्च पञ्च च। मुहूर्ताश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्थाय खेचराय स्वरूपिणे। पुरुहूत शतमखे विश्ववेधो विधुस्तथा। मुहूर्ताश्च वामपाद नखेषु भावयेन्नमः। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तञ्चराश्चैव वरुणार्यमयो नकान्। मुहूर्ताश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये। वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य। वर्णेशाय नमोऽस्तु ते। गिरिशाहिर्बुध्न्यपूषा जपदस्त्राश्च भावये राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाशाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रिश्च विभावयेत् ऊर्ध्वहस्तदक्षनखेस्वत्यकालाय ते नमः। तुलोच्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्टजीवाश्च विष्णुतिग्मद्युतिन्यसेत् ऊर्ध्ववामहस्तनखेस्वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च न्यसेद्भीमदृशे नमः। सोमवारं न्यसेदास्ये नमो मृतप्रियाय च। भौमवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिकान्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानां मघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्य वशगः सर्वे न कालः कस्यचिद्वशः। तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते। कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चण्डीशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते। विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुकसंयुक्तो जिह्वया ललितः पुनः। क्षतजस्तामसीशोभिः स्थिरात्मा विद्युतायुतः। नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे। आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठेच्छृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः। तस्य मृत्योर्भयं नैव शतवर्षावधि प्रिये। ज्वराः सर्वे विनश्यन्ति दद्रो विस्फोटकच्छुकाः। दिवाशौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्मरक्षे च यदा शौरिर्जपेदेतत्सहस्रकम्। वेधगे वामवेधे वा जपेदर्धसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा। तत्तद्राशौ भवेद्यावत् पठेत्तावद्दिनावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे। गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च। गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रयं वाथ शतयुग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे ह्यथवा जलसन्निधौ। पुण्यक्षेत्रे स्वत्थमूले तैलकुम्भाग्रतो गृहे। नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना। श्रोतव्यं पठितव्यं च साधकानां सुखावहं। परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं। कालक्रमेण कथितं न्यासक्रमसमन्वितं। प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे। पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं। नाग्नितो न जलाद्वायुर्देशे देशान्तरेऽथवा। नाकाले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टिकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदिच्छेत् आत्मनो हितं। कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। श्रीशनिदेवार्पणमस्तु। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः। शम्भुर्महाकाल शनिः पुरारिर्जयत्यशेषा सुरनाशकारी। मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं। प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक। अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं। तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रिये तमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवधुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणम् आयुवृद्धिकरं नृणां। यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जान्वों तुडुचरं न्यस्य पादयोस्तु शनैश्चरम्। एवं न्यासविधिं कृत्वा पश्चात्कालात्मनः शनैः न्यासं ध्यानं प्रवक्ष्यामि तनौ स्यार्वा पठेन्नरः। कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते। मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः सौरये च नमस्तेस्तु गण्डयोर्विन्यसेद् ऋतून् श्रावणं भावयेद्दक्ष्ण्योर्नमः कृष्णनिभाय च। महोग्राय नमो भार्दं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे। नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षन्यसेत् बाह्वोर्महारौद्राय ते नमः। ऊर्ध्वलोकाय निवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वै चोदरे न्यसेत्। मन्दगाय नमो मेढ्रे न्यसेद्वरफाल्गुनं तथा ऊर्वोर्न्यसेच्चैत्रमासं नमः शिवो भवाय च। वैशाखं विन्यसेज्जान्वोर्नमः संवर्तकाय च। जङ्घयोर्भावयेज्ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा। कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च। न्यसेन्मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च। विष्णुभं भावयेज्जङ्घो भये शिष्टतमाय ते जानुद्वये धनिष्ठां च न्यसेत्कृष्णरुचे नमः। ऊरुद्वये वारुणान्। न्यसेत्कालभृते नमः। पूर्वभाद्र्यां न्यसेन्मेढ्रे जटाजूटधराय च। पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा। रेवतीं च न्यसेन्नाभो नमो मन्दचराय च। गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च। नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्। न्यसेत्कृत्तिकां हृदये नमस्तैलप्रियाय च। रोहिणीं भावयेद्धस्ते नमस्ते खड्गधारिणे। मृगं न्यसेत्तद्वाम हस्ते त्रिदण्डोल्लसिताय च। दक्षोर्ध्वभावयेद्रौद्रं नमो वै बाणधारिणे। पुनर्वसु मूर्ध नमो वै चापधारिणे। तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहौ चोग्रचापाय ते नमः। मघां विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगरक्षं च नमः क्रूरग्रहाय च। भावयेद्दक्षनासायाम् अर्यमाणश्च योगिने। भावयेद्वामनासायां हस्तरक्षं धारिणे नमः। त्वाष्ट्रं न्यसेद्दक्षकर्णे कृशरान्नप्रियाय ते। स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयाय ते। विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये। मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनाय ते। साक्रं न्यसेच्च शिरसि नमः संवर्तकाय च। विस्कुम्भं भावयेच्छीर्षे सन्धौ कालाय ते नमः। प्रीतियोगं भ्रुवोः सन्धौ महामन्दं नमोऽस्तु ते। नेत्रयोः सन्धावायुष्मद् योगं भीष्माय ते नमः। सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च। शोभनं भावयेत्कर्णे सन्धौ पिण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत्। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च। तन्मूलसन्धौ शूलं च न्यसेद् उग्राय ते नमः। तत्कूर्परे न्यसेद्गण्डे नित्यानन्दाय ते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तदङ्गुलीमूल सन्धौ कृष्णाय ते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः। तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांस दक्षपार्श्व सन्धौ कालात्मने नमः। परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते। न्यसेद्दक्षोरुसन्धौ च शिवं वै कालसाक्षिणे। तज्जानौ भावयेत्सिद्धिं महादेहाय ते नमः। साध्यं न्यसेच्च तद्गुल्फ सन्धौ घोराय ते नमः। न्यसेत्तदङ्गुलीसन्धौ। शुभं रौद्राय ते नमः। न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत् सद्योगिने नमः। ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः। न्यसेत्तदङ्गुलीसन्धौ नमो भव्याय वै धृतिं। चर्मणि भवकर्णं भावयेद्यज्वने नमः। बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते। कौलवं भावयेदस्थि नमस्ते सर्वभक्षिणे। तैतिलं भावयेन्मसि आममांसप्रियाय ते। गरं न्यसेद्वपायां च सर्वग्रासाय ते नमः। न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते। वीर्ये विभावयेद्विष्टिं नमो मन्युग्रतेजसे। रुद्रमित्रपितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपादौ नखेषु भावयेन्नमः। खगेशाय च खस्थाय खेचराय स्वरूपिणे। पुरुहूतशतमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपादौ नखेषु भावयेन्नमः। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तञ्चराश्चैव वरुणार्यमयोनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये। वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिशाहिर्बुध्न्यपूषा जपस्दस्त्राश्च भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे। राशिनाशाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रिश्च विभावयेत्। ऊर्ध्वहस्तदक्षनखेष्वत्यकालाय ते नमः। तुलोच्चस्थाय सौम्याय नक्रकुम्भगृहाय च। समीरत्वष्टजीवाश्च विष्णुतिग्मद्युतिन्यसेत्। ऊर्ध्ववामहस्तनखेष्वन्यग्रहनिवारिणे। तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च न्यसेद्भीमदृशे नमः। सोमवारं न्यसेदास्ये नमो मृतप्रियाय च। भौमवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिकान्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानां मघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसारो भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चण्डीशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुकसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसीशोभिः स्थिरात्मा विद्युतायुतः। नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठेच्छृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये। ज्वराः सर्वे विनश्यन्ति दद्रो विस्फोटकच्छुकाः। दिवाशौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्मरक्षे च यदा शौरिर्जपेदेतत्सहस्रकम्। वेधगे वामवेधे वा जपेदर्धसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा तत्तद्राशौ भवेद्यावत् पठेत्तावद्दिनावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रयं वाथ शतयुग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायुर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदिच्छेत् आत्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। श्रीशनिदेवार्पणमस्तु।